ओगुं सुवः ॐ महः ॐ महः ॐ जनः ॐ जनः ॐ तपः ॐ तपः ॐ सत्यम् ओगुं सत्यम् ॐ तत्सवितुर्वरेण्यम् ॐ तत्सवितुर्वरेण्यम् भर्गो देवस्य धीमहि भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् धियो यो नः प्रचोदयात् ओमापः ओमापः ज्योतिरसः ज्योतिरसः अमृतम् ब्रह्म अमृतम् ब्रह्म भूर्भुवस्सुवरो भूर्भुवस्सुवरो मम मम उपात्त दुरितक्षयद्वारा दुरितक्षयद्वारा श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थम् श्रीपरमेश्वरप्रीत्यर्थम् शुभे शुभे शोभने शोभने मुहूर्ते मुहूर्ते श्रीमहाविष्णोः श्रीमहाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य ईशान्यप्रदेशे कृष्णागोदावर्योः मध्यदेशे समस्तदेवता ब्राह्मण हरिहर गुरुचरण सन्निधौ अस्मिन् वर्तमान व्यावहारिक चान्द्रमान श्री पार्थिवनाम संवत्सरे दक्षिणायने ग्रीष्मऋतौ आषाढमासे शुक्लपक्षे पूर्णिमायाम् बृहस्पतिवासरे शुभनक्षत्रे शुभयोगे शुभकरण एवं गुण विशेषण विशिष्टायाम् शुभतिथौ श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थम् प्रातःसन्ध्यामुपासिष्ये आपोहिष्ठा मयो भुवः तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमो रसः तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरंग मामवः यस्य क्षयाय जिन्वथ आपो जनयथाचनः